पतिरुवाच सरस्वती नमस्यामि चेतनां हृदि संस्थितां कण्ठस्थां पद्मयो निम् त्वां सदा मतिदां वरदां चैव सर्वकामफलप्रदां केशवस्य प्रियां देवीं वीणहस्तां वरप्रदां मन्त्रप्रियां सदा कुमतिध्वंसकारिणीं स्वप्रकाशां निरालम्बां अज्ञानतिमिरापहां मोक्षप्रियां शुभां नित्यां सुभगां शोभनप्रियां पद्मोपविष्टां कुण्डलिनीं शुक्लवस्त्रां मनोहराम् आदित्यमण्डले लीनां प्रणमामि जनप्रियाम् ज्ञानाकारं जगद्वीपां भक्तविन्दविनाशिनीम् इति सत्यं स्तुता देवी वागिशेन महात्मना आत्मानं दर्शयामास शरदिन्दुसमप्रभां श्रीसरस्वत्यरुवाच वरं भद्रं त्वं यत्ते मनसि वर्तते बृहस्पत्यरुवाच प्रसन्ना यदि मे दी पर प्रय्छ मे श्री सरस्वतीवाच दत्म ते निर्मल ज्ञानम कुमतीध्वंसकारक स्त्रे न मक्त ये स्तुंती सदा ना लभं ते मम तु्यपराक्र कवित्वं मत्प्रसादेन प्राप्नुवन्ति मनोगतं त्रिसन्ध्यं प्रयतो भूत्वा यस्त्विमं पठते नरः तस्य कण्ठे सदा वासं करिष्यामि न संशयः इति श्रीरुद्रयामले श्रीबृहस्पतिर्विरचितं सरस्वतिस्तोत्रं सम्पूर्णम्